मम नाम के रामल नायक। अहम चतुर्थी कक्षायां पठामि। मम पाठशाला नाम श्री विद्यारण्य आवास विद्यालयम् अडकापल्ली। एषः कः? एषः हनुमन्तः। एषः कः? एषः दण्डदीपः। एषः का? एषः अम्बा। एषः का? एषः घंटी। एषः सः कः? सः वैद्यः। सः कः? सः सूर्यः। सः कः? सः मयूरः। सः कः? सः वृक्षः। सः कः? एषः का? एषः बालिका। एषः का? एषः रक्षकभटा। सः कः? सः सरस्वती। सा का? सा माला। सा का? सा भरतमातः। सा का? सा कूपी। एतत् किम्? एतत् फलम्। एतत् किम्? एतत् पुस्तकम्। అందరికీ ధన్యవాదాలు।